मम कार्यं संस्कृतकार्य इति कार्यक्रमे मानसः भवतां सर्वेषां हार्दं स्वागतं विहरामि। मित्राणि, अद्य वयं भारतभ्रमणावसरे गच्छामः उत्कलप्रान्तं। तत्र पुनः गच्छामः बरगडजिल्लां। बरगडजिल्लां गत्वा वयं तत्र गच्छामः भट्लिनगरं, यत्र वर्तते पश्चिमोत्कलस्य श्रीक्षेत्रं दधिवावनक्षेत्रम्। आगच्छन्तु वयं पश्यामः दधिवावनमन्दिरम्। प्रायतः 16 शतके यदा उत्कलराज्यस्य गजपति महाराजः मुकुन्ददेवः अत्र भ्रमणावसरे आगतः आसीत्, तदा भगवतः श्रीजगन्नाथस्य स्वप्नादेशकारणात् अत्र एकां जगन्नाथप्रतिमां स्थापनं कृतवान् आसीत्। तदारभ्य अत्र श्रीदधिवावनदेवस्य पूजनम् आरब्धम्। कालान्तरे श्रीजगन्नाथस्य परमभक्तेन भक्त परमानन्देन अत्र पूजादायित्वं स्वीकृतम् आसीत्। भक्त परमानन्दस्य पुत्रवधूः कमलादेवी श्रीदधिवावनदेवस्य परमसेविका आसीत्। एकदिनं दधिवावनकुटीरे अग्निसंयोगः जातः। तत्र मम देवः दग्धः इति उक्त्वा कमला अपि देवगृहं प्रविश्य दधिवावनदेवेन सह दग्धा अभवत्। तस्मिन्नेव दिने श्रीदधिवावनदेवः स्वप्नादेशेन अवदत् यद् अहं कमलया सह शिलारूपेण चक्रतीर्थेति पुष्करिणी मध्ये अस्मि। आवयोः उद्धारं कृत्वा मन्दिरमेकं निर्माय पूजनं कुर्वन्तु इति। तथैव जातम्। शिला अपि लब्धा। तया शिलया श्रीदधिवावनदेवस्य मूर्तिः निर्मिता जाता, कमलादेव्याः अपि। तस्मात् दिनात् कमलायाः नाम सतीहारी जाता। आविर्भूतदेवस्य श्रीदधिवावनस्य प्रसिद्धिः अत्र वर्तते। श्रीदधिवावनदेवस्य रथयात्रा, स्नानयात्रा, चन्दनयात्रादयः बहु पुनः एकस्य नूतनस्थानस्य नूतनं विवरणं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं भवन्तः सुखेन भवन्तु, आनन्देन भवन्तु, संस्कृतचलच्चित्रं पश्यन्तु। मिलामः। नमस्कारः।